హాయ్ హలో అండి నమస్తే అందరికీ మన ని కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి పక్కనే ఉన్న ని గట్టిగా కొట్టేయండి ఓం శ్రీ రామాయ నమ రామభద్రాయ నమ రామచంద్రాయ నమ శాశ్వతాయ నమ రాజీవలోచనాయ నమ श्रीमते नमः ॐ राजेन्द्राय नमः ॐ रघुपुङ्गवाय नमः ॐ जानकीवल्लवाय नमः ॐ चैत्राय नमः ॐ जितमित्राय नमः ॐ जनार्दनाय नमः ॐ विश्वामित्रप्रियाय नमः ॐ दान्ताय नमः ॐ शरणत्राणतत्पराय नमः ॐ वालीप्रमदनाय नमः ॐ वाग्मिने नमः ॐ सत्यवाचे नमः ॐ सत्यविक्रमाय नमः ॐ सत्यव्रताय नमः ॐ व्रतादराय नमः ॐ सदाहनुमदाश्रियातय नमः ॐ कौसलेयाय नमः ॐ करध्वंसिने नमः ॐ विराधवदपण्डिताय नमः ॐ विभीषणपरितात्रे नमः ॐ हरकोदण्डकण्डनाय नमः ॐ सप्ततालप्रभेत्रे नमः ॐ दशग्रीवशिरोहाराय नमः ॐ जामादज्ञमहादर्पदळनाय नमः ॐ ताटकन्तकाय नमः ॐ वेदान्तसाराय नमः ॐ वेदात्मने नमः ॐ भवरोगस्य भेषजाय नमः ॐ दूषणत्रिशिरोहन्त्रे नमः ॐ त्रिमूर्तये नमः ॐ त्रिगुणात्मकाय नमः ॐ त्रिविक्रमाय नमः ॐ त्रिलोकात्मने नमः ॐ पुण्यचारित्रकीर्तनाय नमः ॐ त्रिलोकरक्षकाय नमः ॐ दन्विने नमः ॐ दण्डकारण्यकर्तनाय नमः ॐ अहल्याशापशमनाय नमः ॐ पितृवक्ताय नमः ॐ वरप्रदाय नमः ॐ जितेन्द्रियाय नमः ॐ जितक्रोधाय नमः ॐ जितामित्राय नमः ॐ जगद्गुरवे नमः ॐ वृक्षवानरसंगातिने नमः ॐ चित्रकूटसमाश्रयाय नमः ॐ जयन्तत्राणवरदाय नमः ॐ सुमित्रापुत्रसेमिताय नमः ॐ सर्वदेवादिदेवाय नमः ॐ मृतवानरजीवनाय नमः ॐ मायामारीचहन्त्रे नमः ॐ महादेवाय नमः ॐ महाभुजाय नमः ॐ सर्वदेवस्तुत्याय नमः ॐ सौम्याय नमः ॐ ब्रह्मण्याय नमः ॐ मुनिसंस्तुताय नमः ॐ महायोगिने नमः ॐ महोदराय नमः ॐ सुग्रीवे पित्सराद्यताय नमः ॐ सर्वापुण्यादिकफलाय नमः ॐ स्मृतसर्वाशुनासनाय नमः ॐ आदिपुरुषाय नमः ॐ परमपुरुषाय नमः ॐ महापुरुषाय नमः ॐ दयासाराय नमः ॐ पुण्योदयाय नमः ॐ पुराणपुरुषोत्तमाय नमः ॐ स्मितवक्त्राय नमः ॐ मितवासिने नमः ॐ पूर्ववाशिने नमः ॐ राघवाय नमः ॐ अनन्तगुणगम्भीराय नमः ॐ धीरोदात्तगुणोत्तमाय नमः ॐ मायामानुषचारित्राय नमः ॐ महादेवादिपूजिताय सेतुकृते नमः ॐ जितवारसाय नमः ॐ सर्वतीदमयाय नमः ॐ हरये नमः ॐ श्यामगाय नमः ॐ सुन्दराय नमः सूराय नमः ॐ पीतवाससे नमः ॐ धनुर्धराय नमः ॐ सर्वयज्ञादिपाय नमः ॐ यज्विने नमः ॐ जरामरणवर्जिताय नमः ॐ विभीषणप्रतिष्ठात्रे नमः ॐ सर्वावगुणवर्जिताय नमः ॐ परमात्मने नमः ॐ परस्मै ब्रह्मणे नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै दाम्ने नमः ॐ पराकाशाय नमः ॐ परात्पराय नमः ॐ परेशाय नमः ॐ पारगाय नमः ॐ सर्वदेवात्मकाय नमः ॐ परस्मै नमः इति श्रीरामाष्टोत्तरशतनामावनिसम्पूर्णम्